अस्याम ईपीजी संस्कृत पाठशालायां भवतां समेषां स्वागतम। मम नाम डॉक्टर सुंदर नारायण झा, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्य पदे कार्यरतोऽस्मि। अद्य हिरण्यगर्भ सूक्तम् अधिकृत्य पाठः भविष्यति। हिरण्यगर्भ सूक्तम् ऋग्वेदस्य दशम मंडलस्य 21-शततमं सूक्तम् अस्ति। अत्र पूर्वम् अस्य पाठस्य प्रस्तावना उपस्थाप्यते। समस्ते विश्वमण्डले वेदस्य स्थानम् अति आदरणीयम् अस्ति। वेद इति शब्दश्रवणेनैव चतस्रीणां संहितानां बोधो भवति। ऋग्वेद संहिता, यजुर्वेद संहिता, सामवेद संहिता, अथर्ववेद संहिता च। वेद इति पदम् आद्युदात्तो यदा भवति तदा ग्रंथवाची भवति। यदा हि वेद शब्दः अन्तोदात्तो भवति तदा कुशमुष्टिवाची भवति। अयम् आद्युदात्तः वेद शब्दः ग्रंथवाची, ग्रंथस्य वाचकः। वेद शब्दस्य अर्थो भवति ज्ञानम्। ज्ञानम् लौकिकं वा पारलौकिकं वा इत्यस्मिन् विषये उच्यते यत् इष्टप्राप्त्यनिष्टपरिहारयोरलौकिकमुपायं यो ग्रंथो वेदयति स वेदः। इष्टप्राप्तिः अस्माकं कल्याणाय, अस्माकं हिताय यत् कल्प्यते तत् इष्टम्। अस्माकं कल्याणं यत्र निहितं नास्ति तत् अनिष्टम्। इष्ट प्राप्तेः अनिष्टस्य परिहाराय च अलौकिकः यो उपायः स ग्रंथः वेद इति उच्यते इति सायणाचार्येण पदवाक्य प्रमाण पारावार पारिणेन उक्तम् स्वकीयायां ऋग्वेद भाष्य भूमिकायां। वेदस्य स्थानं महत्वपूर्णम् इति पूर्वम् उक्तम्। विश्वे समस्ते समस्त वाङ्मयेषु वैदिक वाङ्मयस्य स्थानमपि उत्कृष्टमस्ति। वेदाध्ययनेन सर्वमपि ज्ञानं प्राप्तुं शक्यते, यतो हि भगवता मनुना प्रोक्तं वेद विषये सर्वज्ञानमयो हि सः। सः इत्युक्ते वेदः सर्वज्ञानमयः। सर्वाणि ज्ञानानि विज्ञानानि च अस्मिन् वेदे निहितानि सन्ति। समस्त संसारस्य यानि ज्ञानानि तानि अत्र वर्तन्ते इति सर्वज्ञान प्रतिपादकत्वात् वेदस्य महत्वं वरीवर्ति। वेदे चतस्रः संहिताः वेदानां सन्ति इत्यपि पूर्वम् उक्तम्। तत्र ऋग्वेदस्य स्थानं महत्वपूर्णं वर्तते, यतो हि ऋक् इति पदस्य अर्थः भवति ऋच्यते स्तूयते यया सा ऋक्। अत्र देवतानां स्तुतिः वर्तते। अतएव देवतानां स्तुति प्राधान्यानां ऋचां समुदायः एव ऋक् इति पदेन बोध्यते। सा ऋक् एव ऋचा भवति। तास्त्रिविधाः ऋचः, त्रिविधा ऋचः भगवता यास्केन स्वकीये निरुक्त ग्रंथे दैवतकांडे एवं उक्तं यत् यस्य मंत्रस्य प्रयोगः यया कामनया यस्यै देवतायै ऋषिभिः कृतं तस्य मंत्रस्य तस्य सूक्तस्य च सा एव देवता भवति। ऋग्वेदस्य बहुलेऽस्मिन् सूक्ते एकस्य सूक्तस्य एका एव देवता भवति। विरले हि सूक्ते एवं दृश्यते यत् एकस्मिन् सूक्ते 4-5 वा देवताः भवन्ति इति। परन्तु अद्य अस्माकं पाठः अस्ति ऋग्वेदोक्तं हिरण्यगर्भ सूक्तम्। हिरण्यगर्भ सूक्तं यथा नाम्ना वयं जानीमः हिरण्यगर्भः। हिरण्यम् इति स्वर्णस्य नाम।
स्वर्ण रूपस्य अंडस्य मध्ये विराजमानः यः पुरुषः स हिरण्यगर्भः हिरण्मयाण्डभूतः जगद्बीज पुरुषः स एव हिरण्यगर्भः वर्तते। सोऽयं हिरण्यगर्भः विराट पुरुषः इति पुरुष सूक्ते उक्तः। विराट रूपेण पुरुष सूक्ते वर्णितः अयमेव हिरण्यगर्भः। नासदीय सूक्ते यस्य परमात्मनः विषये वर्णनं कृतं यस्य परमात्मनः वर्णनं तत्र नासदीय सूक्ते अस्ति। तस्मात् परमात्मनः सकाशात् या प्रथमा सृष्टिः अभवत् सा सृष्टिः हिरण्यगर्भः आसीत्। हिरण्यगर्भ सूक्तस्य परिचयो महत्वं च स्थाप्यते। ऋग्वेदस्य 10मे मण्डले 91-शततमं सूक्तम् अस्ति। तेषु 91-शततमेषु सूक्तेषु 21-शततमं सूक्तम् इदं हिरण्यगर्भ सूक्तम्। अत्र हिरण्यगर्भ सूक्ते 10 ऋचः सन्ति। अस्य देवता परमात्मा परमेष्ठी प्रजापति। अत्र त्रिष्टुप् छन्दः वर्तते। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सौदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। हिरण्यगर्भः समवर्तत अग्रे। अग्रे सर्वप्रथमम्। नासदीय सूक्ते यथा प्रलयावस्थायां कीदृशी स्थितिरासीत् इत्यस्य चर्चा वर्तते तथैव अत्र प्रलयावसानानन्तरम् अग्रे इति कथनेन प्रलयावसानानन्तरं यदा परमात्मना सृष्टिरारब्धा तदानीम् आरभ्य प्रथमं कः उत्पन्नः इति प्रश्नोत्पद्यते चेत् उच्यते हिरण्यगर्भः समवर्तत अग्रे। अग्रे इति सर्वप्रथमम्। प्रलयावसानानन्तरं सर्वप्रथमं हिरण्यगर्भ नामकः पुरुषः समवर्तत उत्पन्नो भवत्। भूतस्य जातः पतिरेक आसीत् स एव हिरण्यगर्भः जातः उत्पन्नः सन् भूतस्य प्राणिमात्रस्य चराचरात्मकस्य संसारस्य जगतः अस्य एकः एकलः अद्वितीयः सन् स्वामी ईशः प्रभुः आसीत्। सौदाधार पृथिवीं द्याम् उत इमाम्। स परमात्मा हिरण्यगर्भ रूपः पृथिवीं दाधार। अत्र पृथिवी इति अंतरिक्ष नामसु पठितं निरुक्ते। अतः पृथ्वी शब्देन अंतरिक्षस्य बोधो जायते। अंतरिक्ष रूपेण अत्र पृथ्वी स्तुता। सौदाधार पृथिवीं। पृथ्वी इत्युक्ते अंतरिक्षं। द्याम् द्युलोकं दाधार। स एव परमात्मा द्युलोकस्यापि धारणम् अकरोत्। धारणम् अकरोत् इत्युक्ते द्युलोकस्य निर्माणम् अकरोत्। हिरण्यगर्भ एव अंतरिक्षलोकस्य धारणं कृतवान्। स एव द्युलोकमपि धृतवान्। उत इमाम् इमां पृथिवीं दृश्यमानां पृथिवीं भूमिं इमां भूमिमपि दाधार स एव। स दाधार पृथिवीं द्याम् उत इमां। स एव परमात्मा अंतरिक्ष दाधार। स एव परमात्मा द्युलोकं दाधार। स एव परमात्मा इमां भूमिमपि दाधार। कस्मै देवाय हविषा विधेम। अत्र इदम् उच्यते यत् कः इति शब्दस्य चतुर्थी विभक्तौ एकवचने भवति कस्मै। कस्य कृते इत्यर्थे प्रयुज्यते। परन्तु अत्र कस्मै इति कथनेन कस्य कृते इत्यर्थः न बुध्यते। यतोहि प्रजापतिर्वै कः इति ब्राह्मण ग्रन्थेषु उक्तम्। प्रजापतेः अपरं नाम क इति अस्ति। प्रजापतिर्वै कः। कस्मै तस्मै प्रजापतये
तस्मै प्रजापतये कौसंज्ञकाय प्रजापतये देवाय दानशीलाय द्योतमानाय प्रकाशमानाय सर्वव्यापकाय हविषा पुरोडासादिभिर्द्रव्यैः विधेम पूजयेम। कौसंज्ञकाय अस्मै प्रजापतये पुरोडासादिभिः द्रव्यैः पूजयाम विधेम परिचरेम सेवेम इत्यर्थः। द्वितीयः मंत्रः य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविखा विधेम। यह परमात्मा आत्मदा, आत्मा कथनेन शरीरस्य बोधो भवति, शरीराभ्यन्तर्गतं विराजमानस्य प्राणस्य बोधो भवति। यावत् प्राणः अस्माकं शरीरे तिष्ठति तावदेव अस्माकं जीवनं, जीवनस्य दाता इत्यर्थोपगम्यते। य आत्मदा बलदा, बलं ददातीति बलदा, स हि परमात्मा बलस्य दाता अस्ति। आत्मनः दाता अस्ति आत्मदा रूपेण, बलस्य दाता अस्ति बलदा रूपेण। य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं, यस्य प्रशिशं प्रशासनं विश्व उपासते, समस्तमपि विश्वं समस्तं चराचरं जगत् उपासते मन्यते स्वीकरोति। यस्य देवाः प्रशिशं उपासते, यस्य प्रशिशं यस्य प्रशासनं देवापि स्वर्गस्था ये इंद्रादयो देवाः सन्ति ते अपि देवाः यस्य प्रशासनं स्वीकुर्वन्ति स परमात्मा आत्मदा बलदा च अस्ति। यस्य छाया अमृतं मृत्युः, अमृतं मृत्युश्च यस्य छाया रूपेण वर्तते। अमृतं नाम किम? अमरण धर्मानशीलम अमृतम। मृत्युः मरणम, यो जन्म गृह्णाति तस्य मृत्युः सुनिश्चितं भवति इत्यपि वयं जानीमः। यस्य मृत्युः भवति तस्य पुनरागमनं भवति, यतो हि षड्भाव विकारा भवन्तीति वार्ष्यायणिः। निरुक्तकाराः वार्ष्यायणिः कथयन्ति यत् षड्भाव विकाराः भवन्ति। जायते अस्ति विपरिणमते वर्धते अपक्षीयते विनश्यति इति षड्भाव विकाराः सन्ति। जायते इत्युक्ते जन्म गृह्णाति, अस्ति यदा सत्तायाम् आगच्छति, यदा गर्भे जन्म गृह्णाति कश्चित् जीवः बालकः इदानीं बहिः दृश्यमानः नास्ति तदा जायमानोऽस्ति। इदानीं गर्भे तस्य निर्माणं भवति, नास्ति इत्यपि वक्तुं न शक्यते। अस्याम् अवस्थायाम् अस्त्येव इत्यपि न वक्तुं शक्यते, यतो हि साक्षान्न दृश्यते, तस्य उपस्थितिः नास्ति, तस्य सत्ता नास्ति, अतएव स अस्त्येव इत्यपि न वक्तुं शक्यते, स नास्ति तदपि न वक्तुं शक्यते, अतएव जायते इत्युच्यते। यदा गर्भात् स जीवः बहिरागच्छति, अत्र जन्म गृह्णाति, तस्य शरीरम अस्माभिः दृश्यते, तदानीम् अस्मिन् लोके तस्य सत्ता भवति, अतएव तदानीम् उच्यते अस्ति। द्वितीयः भावः अस्ति अस्ति। विपरिणमते, इदानीम् अंगुल्यादिकं लघु लघु आसीत्, इदानीं तस्य आकारः लघु आसीत्, इदानीं किंचित् परिवर्तनं भवति। कृशः आसीत्, किंचित् परिवर्तनं भवति, अतएव विपरिणमते, परिवर्तनं भवति, तस्य शरीरे परिवर्तनं भवति, तस्य बुद्धौ परिवर्तनं भवति, तस्य क्रियाकलापे परिवर्तनं भवति। इदानीं किमपि न वदति स्म, इदानीं वदति, किमपि परिवर्तनं जातं, तत् विपरिणमते। इदानीं वर्धते, वर्धते शरीरेणेति वा वर्धते विजयेनेति वा, विजयेन वर्धते शरीरेण वर्धते, उभाभ्यां वर्धते तर्हि वर्धते। यदा स वृद्धिमाप्नोति तस्य इन्द्रियाणि दृढ़ानि भवन्ति, तेन वर्धते। स किमपि ज्ञानम् अर्जयति, धनम् अर्जयति, कोशः स्थापयति,
यशः अर्जयति तर्हि विजयेन वृद्धि भवति। वर्धते विजयेनेति वा वर्धते शरीरेणेति वा। विजयेन वर्धते शरीरेण वर्धते उभाभ्यां वर्धते इति वर्धते। वृद्ध्यनन्तरम् अपक्षयो भवति। इदानीं कर्णः शृणोति, नासिकाघ्राणं करोति, वाक्तत्वं किमपि वक्तुं समर्थोऽस्ति, पादः चलति, हस्तो गृह्णाति, परन्तु आगतायां वृद्धावस्थायां सत्यां नासिकाघ्राणे अल्पत्वं गच्छति। कर्णः श्रवणे अल्पत्वं गच्छति, हस्तः ग्रहणे अल्पत्वं गच्छति, पादः गतिकरणे अल्पत्वं गच्छति। तर्हि अपक्षयः भवति। पंचमो भावः अपक्षयः। यदा अपक्षयो भवति अंतिमो विकारः विनाशः। तदानीम् अपक्षयानन्तरं सजीवः मृत्युमाप्नोति। एतावत् पर्यन्तं षड्भाव विकारेषु आगतं तथ्यद्वयं जन्म मृत्युश्च। जन्म इत्युक्ते अमरत्वं, मृत्यु इति कथनेन मृत्योः बोधः। स जन्म मृत्यु इति उभे अपि तस्य परमात्मनः छायारूपे स्तः। यस्य छायामृतं मृत्युः कस्मै देवाय हविषा विधेम। तस्मै कौसंज्ञकाय अस्मै देवाय दानशीलाय हविषा पुरोडासादि द्रव्येन विधेम परिचरेम सेवेम इत्यर्थः। तृतीयः मंत्रः यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदः चतुष्पदः कस्मै देवाय हविषा विधेम। यह परमात्मा प्राणतः प्रश्वसतः श्वासं गृह्णतः निमिषतः अक्षिपक्ष्म चलनं कुर्वतः महित्वैक इद्राजा जगतो बभूव स्वकीयेन माहात्म्येन। महित्वा स्वकीयेन माहात्म्येन एकः इत् राजा जगतः बभूव। अस्य जगतः एकः अद्वितीयः राजा प्रभुः बभूव आसीत्। एकलः स एव अस्य संसारस्य स्वामी आसीत्, ईश्वरः आसीत्। स एव अक्षिपक्ष्म चलने वर्तते, स एव प्रश्वासे वर्तते। यः प्राणतः निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदः। अस्य द्विपदः यः ईशे द्विपादयुक्तानां पुत्र पौत्रादि प्रजानां मनुष्यादीनां द्विपादयुक्तानां यः ईशे स्वामी अस्ति। चतुष्पदः गवाश्वादीनां चतुष्पादयुक्तानां जीवानां यः ईशे स्वामी अस्ति। य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। कस्मै इत्युक्ते कौसंज्ञकाय अस्मै देवाय दानशीलाय हविषा पुरोडासेन विधेम परिचरेम इत्यर्थः अवगम्यते। चतुर्थः मंत्रः अस्ति हिरण्यगर्भसूक्तस्य यस्ये मे हिमवन्तो महित्वा यस्य समुद्रं रसया सहाहुः यस्ये माः प्रदिशो यस्य बाहु कस्मै देवाय हविषा विधेम। यस्य परमात्मनः इमे हिमवन्तः। हिमवन्तः पर्वताः हिमालयादयः। हिमालयादिषु पर्वतेषु हिमाः भवन्ति, अतएव हिमवन्तः पर्वताः एते उक्ताः। यस्य इमे हिमवन्तो महित्वा यस्य समुद्रं रसया सह आहुः। यस्य महित्वा यस्य परमात्मनः माहात्म्यम् इमे हिमवन्तो पर्वताः हिमालय सदृशाः कथयन्ति गायन्ति प्रकाशयन्ति। तथा च रसया सह समुद्रम् आहुः। समुद्रं रसया सह। रसा रसा नाम नदी सा अंतरिक्षे वर्तते। इंद्रलोक गमन काले
रसानाम नद्याः दर्शनं भवति। अस्य उल्लेखः सर्मापणि सूक्ते सर्मापणि संवाद सूक्ते ऋग्वेदे वर्तते। तत्र अस्य विशदी चर्चा करिष्यामः। इदानीं रसया सह, रस इत्युक्ते रसो वै सः, रसः परमात्मनः नाम। रसया सह रसेन सह सर्वा अपि नद्यः विश्वमण्डलस्य समुद्रे गत्वा अस्तं गच्छन्ति, समुद्रे गच्छन्ति। समुद्रमभिप्राप्य सर्वा अपि नद्यो समुद्रवद् एव भवन्ति। अतएव रसया सह समुद्रं नदीनां जलैः सह अद्भिः सह तस्य परमात्मनः माहात्म्यम् आहुः कथयन्ति। समुद्रं रसया सह आहुः यस्य महित्वा इति। यस्येमाः प्रदिशो यस्य बाहु, इमाः प्रदिशः यस्य बाहु अस्ति। दिशः प्रदिशः, प्रदिशः इति कथनेन कोणदिशाः बुध्यन्ते। कोणदिशा इत्युक्ते उत्तर पूर्वयोः कोणे ईशान कोणं, पूर्व दक्षिणयोः कोणे अग्निकोणं, दक्षिण पश्चिम कोणे नैऋत्य कोणं, पश्चिम उत्तरयोः कोणे वायव्य कोणं। चतस्रः कोणदिशाः सन्ति। प्रदिशः इमे उच्यन्ते। दिशः प्रदिशश्च, दिशश्च कोणदिशश्च प्रदिशः इत्युच्यन्ते। यस्य इमे प्रदिशो यस्य बाहुः, इमे इति कथनेन प्रदिशः इत्यस्य बोधः। एकत्र यस्य इत्युक्ते दिशः, एकत्र यस्य इत्युक्ते प्रदिशः इत्यस्य बोधः भवति। यस्येमाः प्रदिशो यस्य बाहु, उभावपि बाहु यस्य इमाः प्रदिशः सन्ति। तस्मै कस्मै देवाय हविखा विधेम, तस्मै कौसंज्ञकाय अस्मै प्रजापतये देवाय दानशीलाय हविषा पुरोडास्यादि द्रव्येण विधेम पूजयेम इत्यर्थः। पंचमः मंत्रः पठ्यते। जेन द्यौरुग्रा पृथिवी च दृढा, जेन स्वस्तभितं जेन नाकः, जो अंतरिक्षे रजसो विमानः कस्मै देवाय हविखा विधेम। जेन परमात्मना, द्यौः उग्रा, अयं द्युलोकः विस्तृतीकृतः येन परमात्मना। येन द्यौरुग्रा पृथिवी च दृढा, येन परमात्मना अस्याः भूमेः दृढीकरणं, स्थिरीकरणं, ध्रुवीस्थकरणं कृतं। येन द्यौरुग्रा पृथिवी च दृढा, येन स्वस्तभितं, येन परमात्मना स्वः स्वर्गलोकस्य स्तंभनम आलंभनम कृतम। यस्यालंभे स्वर्गः स्थितः वर्तते उपरि, नो चेत् स्वर्गः अधः पतेत्। यदि स्वर्गः अत्र आगच्छेत् तर्हि किं भविष्यति। सूर्यः श्रूयते अस्माभिः, पठ्यते शास्त्रेषु, शतगुणितो विस्तृतो वर्तते अस्मात् पृथ्वी सकाशात्। तर्हि यदि स्वः लोकः स्वर्गः, स्वः लोकः खलु सूर्यलोकः उच्यते। सूर्यः यदि पृथिव्याम् आगच्छेत् तर्हि किं भवितुमर्हति। वयं जानीमः सिंह राशिः सूर्यस्य स्वराशिः वर्तते। इदानीं भाद्रपद मासे सूर्यः सिंह राशौ स्थितः भवति। अतएव उष्णतायाः आधिक्यं भवति भूतले। भाद्रपद मासे सूर्यस्य तापः अधिको भवति इति ज्योतिर्विदो जानन्ति। सूर्यः 15 कोटि किलोमीटर परिमितं दूरे तिष्ठति पृथ्वीतः। पृथ्वीतः 15 कोटि परिमितं दूरे तिष्ठति। एतावत् दूरे स्थित्वा तस्य तापः एतावत् प्रतप्तो भवति। तेन तापेन वयं तप्ता भवेम। यदि सः सूर्यः अस्यां पृथिव्याम् आगच्छेत् तर्हि अस्माकं का स्थितिः भविष्यति। अतएव उच्यते येन स्वस्तभितं, येन परमात्मना तस्य स्वर्गलोकस्य सूर्यलोकस्य स्तंभनं कृतं, तत्र स्थापितं येन।
ये नाकः नाकः स्वर्गः स्वर्गस्य वाचकः स्वर्गोपि ये न स्थापितः उपरि स्थापितः तस्मै कौसंज्ञकाय अस्मै कस्मै कस्मै इत्युक्ते कौसंज्ञकाय परमात्मने परमेश्वराय देवाय दानशीलाय हविषा पुरोडासादि द्रव्येण विधेम परिचरेम इत्सेवेम इत्यर्थो भवति। इदानीं षष्ठः मंत्रः उच्यते यं क्रन्दसि अवसातस्तभाने अभ्यैक्षेतां मनसा रेजमाने जत्राधिसूर उदितोऽपि भाति कस्मै देवाय हविषा विधेम। यं परमात्मानं क्रन्दसि क्रन्दसि इति कथनेन द्यावा पृथिव्योः बोधो भवति। द्युलोकश्च पृथिवीलोकश्च क्रन्दसि इत्युच्यते। यं क्रन्दसि अवसातस्तभाने अवरक्षणे धातुः रक्षणधिया रक्षणात्मकेन कर्मणा तस्तभाने स्थापितम् अस्ति। यं क्रन्दसि अवसातस्तभाने अभ्यैक्षेतां मनसा रेजमाने अभ्यैक्षेतां मनसा मनसेन्द्रियेण मनसा मनः रूपेण चक्षुषा मनश्चक्षुषा ऐक्षेतां पश्येतां यं क्रन्दसि अवसातस्तभाने अभ्यैक्षेतां मनसा रेजमाने रेजमाने इत्युक्ते प्रकाशमाने प्रकाशमाने मनसा ऐक्षेताम् अभिपश्येताम् यत्राधिसूर उदितो विभाति यत्र यस्मिन् स्थाने अधिष्ठितः सन् सूरः सूर्यः सूर इति शब्दस्यार्थो भवति सूर्यः यत्राधिसूर उदितो विभाति यत्र अधिष्ठितः सन् अयं सूर्यः विभाति प्रकाशते कस्मै देवाय हविखा विधेम कस्मै कौसंज्ञकाय अस्मै देवाय दानशीलाय हविषा पुरोडासादि द्रव्येन विधेम परिचरेम इत्यर्थः। इदानीं सप्तमः मंत्रः पठ्यते आपो हजद्बृहतीर्विश्वमायन् गर्भं दधाना जनयन्तीरग्निं ततो देवानां समवर्ततासुरेकः कस्मै देवाय हविखा विधेम। आपः जलानि ह प्रसिद्धम यत् आपः आपो हजद्बृहतीर् विश्वमायन् गर्भं दधाना जनयन्ती ही अग्निम अग्निम जनयन्ती ही अग्निम उत्पादयन्ती ही आपः यद्बृहती ही आपः महत्यः आपः विश्वं दधाना अग्निम जनयन्ती ही अग्निम उत्पादयन्ती ही सती ही गर्भं दधाना विश्वस्य गर्भं स्थापयत्यः सत्यः वर्तते ततो देवानां ततः तस्मात् आपः सकाशात् देवानां समवर्ततः असुः एकः देवानाम् एकः असुः असुः इति प्राणनाम असुर्वै प्राणः इति ब्राह्मण वचनात् देवानाम् एकः असुः ततो देवानां समवर्ततासुरेकः तस्मात् आपः सकाशात् देवानाम् एकः प्राण विशेषः समुद्भूतः समवर्तत तस्मै कस्मै देवाय हविखा विधेम तस्मै कौसंज्ञकाय अस्मै देवाय दानशीलाय हविषा पुरोडासादि द्रव्येण विधेम परिचरेम इत्यर्थः। यश्चिदापो महिना पर्यपश्यत् दक्षं दधाना जनयन्तीर्यज्ञम् यो देवेक्ष्वधिदेव एक आसीत् कस्मै देवाय हविखा विधेम। यह चित् आपो यस्याः आपः माहात्म्यं पूर्वम् उक्तम् पूर्वस्मिन् मंत्रे
प्रोक्तम ततो देवानां समवर्ततासुरेकः इति तस्मात् आपः सकाशात् देवानां एकः प्राण विशेषः समवर्तत इति उक्तम। यश्चित् आपः महिना पर्यपश्यत्, महिना स्वकीयेन माहात्म्येन परिअपश्यत्, परितो दृष्टवान् परितो व्याप्तो भवत्, सर्वत्र विश्वस्मिन् सर्वत्र प्रकेतं सलिलं सर्वमाइदम् इति नासदीय सूक्ते उक्तम साध्यैः देवैः। अतः आपः सर्वव्याप्तम् अभवत्। आपः शब्दस्यापि निष्पत्तिः पाणिनिना उक्तम आप्लुरि व्याप्तौ धातोः। आप्लुरि व्याप्तौ तेन सर्वव्यापकत्वम् अपः अपि सिद्ध्यत्येव। शब्द निष्पत्ति विधानात् आप्लुरि व्याप्तौ इति धातोः आपः सर्वव्यापकत्वं सिद्धमेव। यश्चिदापो महिना पर्यपश्यत् दक्षं दधाना, दक्षं दधाना, दधाना स्थापयत्यः धारयत्यः सति, आपः दक्षं धारयत्यः सति। दक्षम् इति समर्थस्य बोधकः, सामर्थ्यस्य बोधकः। सामर्थ्यं नाम कार्यं कर्तुं यद्बलं भवति तद्बलं द्विविधम्। आंतरिकं बलं शारीरिकं बलं च, उभयमपि बलं आंतरिकं बाह्यं च दक्षमित्युच्यते। आभ्यन्तरिकी स्थितिः यदा सम्यक् भवति तदा कार्यं सम्यक् भवति। दक्षं दधाना जनयन्तीर्यज्ञं, सा आपः यज्ञं जनयन्त्यः सति दक्षं दधाना सति आसीत्। यो देवेष्वधिदेव एक आसीत् स च दक्ष रूपः यज्ञः, अग्निरूपः यज्ञः, यज्ञरूपः देव विशेषः। देवेषु अधि एकः देवः आसीत्, देवेषु मध्ये एकः अद्वितीयः आसीत्। तस्मै कस्मै देवाय हविषा विधेम कौसंज्ञकाय अस्मै प्रजापतये हविषा पुरोडासादि द्रव्येण विधेम परिचरेम इत्यर्थः। नवमः मंत्रः मानो हिंसी जनिता जह पृथिव्या यो वा दिवं सत्य धर्मा जजानो यश्चापश्चंद्रा बृहतीर्जजानो कस्मै देवाय हविषा विधेम। स देवः यः अद्वितीयः इदानीम् अपां सकाशात् समुत्पन्नः यज्ञरूपः अग्निरूपेण वर्णितः देवानाम् असुः विशेषः देवेष्वधि एकः देवः सः नः मा हिंसीत्, नः अस्माकं हिंसीत हिंसां मा कुर्वीत। जनिता यः पृथिव्या यो वा दिवं सत्य धर्मा जजानो। जनिता इत्युक्ते अस्माकं पौत्र पौत्रादयः प्रजाः जनिताः। तां तां प्रजां मा हिंसीत। जो वा सत्य धर्मा जजानो, दिवं सत्य धर्मा जजानो, सत्यस्य धारकः द्युलोकः, तस्य उत्पादनं यः अकरोत् सः अयं पुरुषः हिरण्यगर्भात्मकः। सोऽयं हिरण्यगर्भः अस्माकं जनिता मा हिंसीः। यश्चापश्चंद्रा बृहतीर्जजान, यः हिरण्यगर्भः विराट पुरुषः, आपश्च चंद्रा च बृहती आपः। आपः सामान्यः आपः न, आपः बृहती, बृहती आपः चंद्राः जजानो, महत्यः आपः जजानो चंद्रा च जजानो। तस्मै कस्मै कौसंज्ञकाय अस्मै देवाय दानशीलाय हविषा पुरोडासादि द्रव्येण विधेम परिचरेम इत्यर्थः। प्रजापते नत्वदेतान्यन्यो विश्वारूपाणि परिता बभूव जत्कामास्ते जुहुमस्तन्नो अस्तु वयगुं श्यामपतयो रयिनाम। हिरण्यगर्भं स्तौति। प्रजापते, हे प्रजापते, नत्वत् एतत् अन्यः
न त्वदेतान्यो विश्वारूपाणि परिता बभूव। विश्वारूपाणि नाना रूपाणि, त्वत् अन्यः कश्चिदपि प्रजापते न त्वत् अन्यो विश्वारूपाणि परिता बभूव। यत् कामास्तेजुहुमः, यत् अस्माकं कामाः, ये कामाः सन्ति, तया कामनया तां कामनां प्राप्तुं वयं ते तुभ्यं जुहुमः, आहुतिं प्रयच्छामः, यज्ञानुष्ठानं कुर्मः, तेन यज्ञानुष्ठानेन प्रसन्नस्त्वं प्रसीद। तथा च अस्माकं कृते तावत् धनं प्रयच्छ येन अस्तु स्याम वयं पतयः रयिणां, वयं रयिणां पतयः स्याम। वयं सर्वे यजमानाः, ऋत्विजः, यज्ञकर्तारः, अनुष्ठातारः, सर्वेपि जीवाः अस्य संसारस्य विश्वस्य रयिणां धनानां, नानाविधानां धनानां, गुप्तधनानां, ध्रुवधनानां, चलधनानां, अचलधनानां, सर्वेषामपि धनानां पतयः स्वामिनः स्याम भवेम इत्यर्थः। इदानीं हिरण्यगर्भ सूक्तोक्त मंत्राणां पाठः संपन्नः, विषय संग्रहः क्रियते। संक्षेपिका। सूक्तमिदं ऋग्वेद संहितायाः दशममण्डलस्य एकविंशत्युत्तरशततमं सूक्तमस्ति। अत्र 10 ऋचः सन्ति। प्रलयावसानानन्तरं हिरण्यगर्भरूपः परमात्मा समभवत्। तस्यैव हिरण्यगर्भस्य अत्र स्तुतिः वर्तते। तस्य नाम्नः चर्चा अस्ति, तस्य रूपस्य वर्णनमस्ति, तस्य कर्मणः वर्णनमस्ति, तस्य बन्धूनाम् अग्निर्यज्ञादीनां वर्णनमस्ति। तस्य स्तुतौ प्रस्तुतमिदं सूक्तं हिरण्यगर्भसूक्त नाम्ना विख्यातमस्ति। स परमात्मा एकः अद्वितीयः अस्ति। स एव ब्रह्मा परपर्यायेन ज्ञायते, यतो हि ब्रह्मणः पुत्ररूपेण तिष्ठति। ब्रह्मणः सकाशात् तस्य उत्पत्तिर्जाता हिरण्यगर्भस्य, अतएव सोऽपि ब्रह्म एव। मनुना प्रोक्तं मनुस्मृतौ तदण्डमभवद्धैमं सहस्रांशु समप्रभं, तस्मिन् यज्ञे स्वयं ब्रह्मा सर्वलोक पितामहः। अप एव ससर्जादौ तासु बीजमवासृजत्। इदं समस्तं जगत् तमसा अभिव्याप्तमासीत्। तदानीं प्रलयकालः। प्रलयावस्थायां तेन परमात्मना शक्तिरूपस्य बीजस्य स्थापनम् अप्सु कृतम्। अप एव ससर्जादौ, अपां सृष्टिः प्रथमं कृता, अनन्तरं तासु बीजम् अवासृजत्, तासु अप्सु बीजं स्थापितवान्। स बीजः अंडरूपो भवत्, तदण्डमभवद्ध्वैमं सहस्रांशु समप्रभं, तस्मिन् यज्ञे स्वयं ब्रह्मा सर्वलोक पितामहः। अतएव सर्वलोक पितामह रूपः अयं हिरण्यगर्भ नाम्ना वर्णितः पुरुषः प्रजापतिः अत्र स्तुतः वर्तते। एतस्य अध्ययनेन सृष्टि विज्ञान संबंधे यद् विज्ञानमस्ति, यद् विशिष्टं ज्ञानमस्ति, यद् रहस्यमस्ति, तस्य प्रकाशनं भवति। अतएव सर्वैरपि अस्य सूक्तस्य अध्ययनं कर्तव्यमेव। जयतु संस्कृतं, जयतु भारतं, जयन्तु वेदाः।